ओम व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके विषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सुहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य द्वितीयपादस्य विचारः चलति। तत्र पूर्वदिने तावत् संख्याया गुणस्य निमाने मयट् इति सूत्रस्य व्याख्यानं सञ्जातम् आसीत्। यत्र निमान निमेय विषये भूयान् विचारः सञ्जातः। अद्य तावत् तस्य पूरणे डट् नान्तादसंख्यादेर्मट् षट् कति कतिपय चतुरां थुक् एतेषां सूत्राणां विचारः भवति। काशिकाकारः तस्य पूरणे डट् इति सूत्रविषये लिखति। तस्य इति षष्ठी समर्थात् संख्यावाचिनः प्रातिपदिकात् पूर्णे इत्यस्मिन् अर्थे डट् प्रत्ययः भवति। तस्य इति षष्ठी समर्थात् इत्युक्ते षष्ठ्यन्तात् संख्यावाचिनः प्रातिपदिकात् पूर्णे इत्यस्मिन् अर्थे डट् प्रत्ययः भवति। पूर्यते अनेन इति पूर्णम्। पूर्णम् इत्यस्य अर्थः भवति अनेन पूर्यते इति पूर्णम्। येन संख्या संख्यानं पूर्यते, येन संख्या संख्यानं पूर्यते संपद्यते सतस्याः पूर्णः। एकादशानां पूर्णः एकादशः, त्रयोदशानां पूर्णः त्रयोदशः। एवं अत्र अनेन डट् प्रत्ययस्य विधानं भवति। यस्मिन् उपसंजाते अन्या संख्या संपद्यते सप्रत्यार्थः। यस्मिन् उपसंजाते यस्मिन् प्रत्यय उपसंजाते अन्या या संख्या संपद्यते सप्रथमार्थात्र वर्धते। ये न भवति पंचानां मुष्टिकानां पूर्णः घटः। अत्र तु न भवति, संख्या विषये एव अत्र भवति। इत्थम् एतस्य व्याख्यानं काशिकाकारः करोति। भाष्यकारः अत्र किं विचारयति, अथ च कैयटस्यापि किं नूतनं व्याख्यानमत्रागतं, नागेशः किम् अधिकं वक्ति इति सर्वविषये वयं तत्र विचारयामः। अत्र षष्ठी तस्य इति वर्तते। षष्ठ्याः सामान्यरूपेण सम्बन्धः अर्थः भवति। अतः अत्र कैयटः कथयति तस्य इति सम्बन्धमात्रं विवक्षितं न एकत्वं, न हि एकस्य पूरणं सम्भवति इति ध्यादिभ्य एव द्विवचन बहुवचनान्तेभ्यः प्रत्यय विधि भवति। अत्र तस्य इति केवलं सम्बन्धमात्रं विवक्षितं, न तु एकवचनम् अत्र विवक्षितं वर्तते इति तस्य तात्पर्यम्। यतो हि एकत्व विवक्षायां कुतश्चिदेव प्रत्ययः स्यात् न सर्वत्र इति कृत्वा अत्र संख्या अविवक्षिता वर्तते। सम्बन्धमात्रमेव विवक्षितं वर्तते। अतः वचनं अत्र विवक्षितं नास्ति। संज्ञा नहीं वचनम् अत्र विवक्षितं नास्ति।
एवं कैयटः एतस्य विषये कथयति। अत्र वार्तिककारः किञ्चित् कथयति, तस्य पूर्णः इति अतिप्रसङ्गः भवति, इहापि प्राप्नोति पञ्चानां मुष्टिकानां पूर्णः घटः। तस्य पूर्णः इत्यस्य अतिप्रसङ्गानाम् अतिव्याप्तिः, अर्थात् न केवलं संख्यावाचिभ्यः एव शब्देभ्यः भवति, अपि तु अन्येभ्यः अपि भवितुमर्हति। कथमिति? पञ्चानां मुष्टिकानां पूर्णः घटः। तत्र पञ्चानां मुष्टिकानां पूर्णः घटः इत्यत्र मुष्टिक शब्दात् स्यात्। एवं पञ्चानां पुष्टिकानां पूर्णः घटः। पुष्टिकात्र पञ्चानाम् उष्ट्रिकानाम् इति लिखितं वर्तते। उष्ट्रिका चर्म विकारः, पात्रविशेषः, मृण्मयो वा पात्रविशेषः। यत् घटमितेन उदकेन पञ्चताः पूर्यन्ते इति तस्य अर्थः नागेशः आह। पञ्चानाम् उष्ट्रिकाणां पूर्णः घटः। एवं एतद् विषये अग्रे वदति यत् एतस्य अतिप्रसङ्गवारणाय अत्र वार्तिकमस्ति। सिद्धं तु संख्या पूर्ण इति वचनात्। अत्र न कश्चन दोषः। यतो हि यत् सूत्रं वर्तते तस्य पूरणे डट् इत्यत्र संख्या अनुवर्तते, तो संख्यावाचकादेव पूर्णार्थे प्रत्ययः भवति। पंचपूर्णम् अस्य, षट्पूर्णम् अस्य, एवं रूपेण तस्य व्याख्यानं भवति। यतो हि एतस्मिन् सूत्रे संख्याया गुणस्य निमाने मैट् इति सूत्रात् संख्या शब्दस्य अत्र अनुवृत्तिर्भवति। अतः अतएव अत्र सिद्धं तु संख्यापूर्ण इति वचनात् सिद्धमेतत् कथं संख्यापूर्ण इति वक्तव्यम्। अत्र संख्यावाचिनः एव शब्दात् पूर्णे अर्थे अत्र प्रत्ययः भवति। संख्यापूर्ण इति वक्तव्यम्। तदा उच्यते एवं घटे प्राप्नोति संख्येयं हि असौ अदभिः पूरयति। तो संख्येयम् असौ अदभिः पूरयति इत्यत्र संख्येन तत्र संख्येयं हि असौ अदभिः पूरयति। पंचभिः पञ्चानाम् उष्ट्रिकाणां पूर्णः घटः इति तत्र पूर्वम् उक्तम् आसीत्। तो संख्येयम् असौ अदभिः पूरयति इति उक्तम् अस्ति। तदा भाष्यकारः एतद् विषये कथयति भवतु न, किन्तु अत्र अस्माकं सिद्धान्तः कः? संख्यापूरणः इति ब्रूमः, न ब्रूमः संख्येयपूर्णः। अत्र भवान् संख्येयपूर्णविषये कथयति। अस्माकं सिद्धान्तः क्या कः वर्तते? संख्यापूर्णः इति वर्तते। यत्र संख्यापूर्णविषये भवति तदैव भवति, संख्येयपूर्णविषये न भवति। पञ्चानाम् उष्ट्रकाणाम् अदभिः घटः पूर्णः इत्यत्र संख्येयः वर्तते उष्ट्रक इति। अत्र तु तथा न, अत्र संख्याग्रहणम् अस्माभिः क्रियते, न तु अत्र संख्येयः अस्माभिः अभिमतः वर्तते। अतः पंचपूर्णम् अस्य, दशपूर्णम् अस्य, एकादशपूर्णम् अस्य इति विवक्षायामेव तत्र डट् प्रत्ययः भवति। संख्येयपूर्णविषये न भवति। अतएव अत्र भाष्यकारः पूर्णे इति वक्तव्यं, न ब्रूमः संख्येयपूर्णे इति। अत्र एतद् विषये
कैयटः प्रतिपादयति संख्या पूरण इति ब्रूमः इति प्रतीकमादाय सः कथयति द्वे संख्या ग्रहणे अनुवर्तेते तत्र एकं प्रकृति विशेषणम् अपरं पूर्ण विशेषणम् अत्र द्वे संख्या ग्रहणे अनुवर्तेते केचते तो प्रथमं संख्या ग्रहणं संख्याया गुणश्रीमाने मयट इति सूत्रे संख्या शब्दः वर्तते अपरं च संख्या ग्रहणं संख्याया अवयवे तयप तो संख्या अवयवे तयप इत्यस्मात् संख्याया गुणस्य निमाने मयट इत्यस्मात् अत्र उभयोः संख्यायाः इति षष्ठ्यन्तयोः पदयोः अत्र अनुवृत्तिर्भवति इत्यर्थः अतः अत्र संख्या पूर्णे इति वक्तव्यम् इत्येतत् संख्या एव अत्र द्वे संख्या ग्रहणे अनुवर्तेते तत्र एकं प्रकृति विशेषणम् अपरं पूर्ण विशेषणम् अर्थात् संख्या वाचिनी एव प्रकृति स्यात् अथ च पूर्णे अर्थे एव स्यात् अन्यत्र न स्यात् संख्या पूर्णे इति ब्रूमः द्वे संख्या ग्रहणे अनुवर्तेते तत्र एकं प्रकृति विशेषणम् अपरं पूर्ण विशेषणम् ततश्च येन पंचत्वादि संख्या संपद्यते स प्रत्यार्थ अथ प्रत्यार्थ का भवेत् उच्यते येन पंचत्वादिकम् आब्रजेत् तो अत्र किमस्ति अत्र एकस्मिन्नेव संख्या ग्रहणे अनुवर्तमाने प्रत्यासत्या संख्या पूर्णे एव प्रत्ययः भवति न तु विप्रकृष्टे पंचत्वादि संख्या संख्येये अनन्तर्भूते वर्तेते अस्माद्धेतोः अत्र द्वयोः अपि संख्यायाः इत्यनयोः पदयोः अत्र अनुवृत्तिर्भवति इति तात्पर्यं वर्तते द्वे संख्ये एतस्य किं तात्पर्यं यद्यपि अस्माभिः तत्तात्पर्यं कथितं संख्यावय तब इत्यस्मात् संख्याया अतिशदन्तायाः कन् इत्यस्मात् संख्यावय तब इत्यस्मात् संख्याया गुणश्रीमाने मैट इत्यस्मात् क्षमताम् अत्र एवं भूतात् सूत्रात् अत्र अनुवर्तेते संख्याग्रहणम् अतएव अत्र संख्यावयते संख्याया गुणश्रीमाने मैट इत्यत्वश इत्युक्तवान् नागेशः अर्थात अत्र तत्र यथा पूर्वं कैयटेन कथितम् एकं संख्या ग्रहणं प्रकृति विशेषणम् अपरं पूर्ण विशेषणं वर्तते तो तत्र एकं संख्याबोधकात् शब्दात् षष्ट्यन्तात् तदर्थ संख्या पूर्णे डट भवति इति सूत्रार्थः निष्पद्यते अर्थात संख्या बोधकम बोधकः यः शब्दः द्वित्री प्रभृतयः तत् षष्ठ्यन्तात् तदर्थम् अर्थात एकादश पूर्णम् अस्य एवं रूपेण एवं अग्रे तावत् तत्रैव वक्ति प्रत्यासत्या इति यत् कथनं वर्तते प्रत्यासत्या संख्या पूर्णे एव प्रत्ययः भवति न तु विप्रकृष्टे पंचत्वादि संख्या संख्येये अनन्तर्भूते अत्र प्रत्यासत्या इत्यस्य तात्पर्यं वक्ति नागेशः प्रवृत्ति निमित्त संख्या पूर्णे तत्संख्या संख्ये भूते ये प्रत्यय न तु तत्संख्या संख्यानंतर भूते पूर्णे प्रत्यय एवं रूपेण नागेशोपि स्वकीयं सिद्धान्तम् अत्र प्रास्तौ
अग्रे तावत् एतस्मिन् विषये कथयति वार्तिककारः। यस्य वा भावादन्यसंख्यत्वं तत्र, यस्य वा भावात् अन्यसंख्यत्वं तत्र। किं तात्पर्यम् एतस्य भाष्यग्रन्थस्य तत्र वार्तिकग्रन्थस्य? अथवा यस्य भावात् अन्या संख्या प्रवर्तते, यस्य भावात् अन्या संख्या प्रवर्तते। भावात् नाम सत्वात् विधानात्। यस्य भावात् अन्य संख्या प्रवर्तते तत्र तत्रेति वक्तव्यम्, तत्र इति वक्तव्यम्। एवमपि द्वितीये अध्याये अष्टमः इति प्राप्नोति। तो एवम् अत्र तादृशः व्यवहारः करणीयः। एवमपि द्वितीयाध्याये अष्टमः इति प्राप्नोति, द्वितीयाध्याये अष्टमः इति प्राप्नोति। सर्वेषामि तेषां भावात् संख्या प्रवर्तते। चरमोपजाते पूर्वस्मिन् अपगते इति वक्तव्यम्। चरमोपजाते, चरमोपजाते इत्यस्य किं तात्पर्यम्? पूर्वस्मिन् संख्येये अनपगते यः संख्येयः पश्चात् उपजायते तस्मात् प्रत्ययः यः भवति तस्य विषये चरमोपजाते इत्युच्यते। एवञ्च द्वितीयाध्याये अष्टम इति प्राप्नुयात्। तो एवं एतस्मिन् विषये अग्रे वदति भाष्यकारः। चरमोपजाते पूर्वस्मिश्च अनपगते इति वक्तव्यम्। एवमपि एकादशी द्वादश्यौ सौविष्टकृति, एकादशी द्वादश्यौ सौविष्टकृति इदं द्वितीयम् इदं तृतीयं दश दशमानि इति न सिद्ध्यति। अत्र द्वितीयम् इदं तृतीयम् इदम् इति सिद्ध्यति। दश दश दशमानि इति न सिद्ध्यति। कथं सूत्रं च भिद्यते। अत्र उच्यते यस्य वा भावात् अन्या संख्या प्रवर्तते इत्यस्य विषयकय्यटा कथयति। न्यासान्तर वा कर्तव्यम्। तेन पंचत्व संख्या भवति अनेन इत्यत्रार्थे पंचमः इति भवति। एवमपि प्रसिद्ध सन्निवेश विशेषस्य संबंधस्य यः द्वितीयः संबंधः। अग्रे तावत् अत्रैव विचारः प्रवर्तते यत् एवमपि इति प्रतीकमादाय कय्यटः कथयति। प्रसिद्ध सन्निवेश विशेषस्य ग्रन्थस्य यः द्वितीयोऽध्यायः यथा इह समर्थः पदविधिः। एवं अत्र एतेषां विचारः अत्र जायते। प्रसिद्ध सन्निवेश विशेषस्य ग्रन्थस्य यः द्वितीयाध्यायः, अत्र द्वितीयाध्यायः इति, अत्र द्वितीया इति प्रयोगोऽपि पूर्णार्थे भवति। द्वौ पूर्णम् अस्य इति द्वितीयः, प्रथमः द्वितीयः तृतीयः चतुर्थः एवं रूपेण भवति। तीय प्रत्ययः भवति द्विशब्दाः त्रिशब्दाः। तद्विषये उच्यते प्रसिद्ध सन्निवेशस्य विषय ग्रन्थस्य यः विशेषः एवं
तो एवं एतद् विषये अग्रे उच्यते समर्थः पदविधि इत्यादि तस्यापि अष्टम शब्देन अभिधानं प्राप्नोति। समर्थः पदविधि इत्यादि तस्यापि अष्टम शब्देन अभिधानं प्राप्नोति तद्भावे अष्टत्व संख्यायाः भावात्। तद्भावे अष्टत्व संख्यायाः भावात् सत्वात् तद्भावे अभावात्। तद्भावे तस्य अभावः भवति। द्वितीयग्रहणं च उपलक्षणम्। अत्र द्वितीयग्रहणं केवलं द्वितीयग्रहणमेव नास्ति, अपि तु अन्येषामपि ग्रहणार्थं तत् उपलक्षणं भवति। उपलक्षणानां स्वबोधकत्वे सति स्वेतरबोधकत्वं। स्वमपि बोधयति, स्वेतर स्वसम्बन्धम् अपरम् अपि बोधयति इत्यर्थः। एवं उपलक्षणस्य तात्पर्यं वर्तते। तो अत्र द्वितीयग्रहण उपलक्षणं न्यायस्य तुल्यत्वात् प्रथमाध्यायादौ अपि अष्टमादि अभिधान प्रसंगात्। कथं यदा तु क्षमतां यतोहि तदभावे अभाव, तदभावे तस्य अभावः भवति, अर्थात् प्रयोगाभावः। द्वितीयग्रहणं च उपलक्षणं न्यायस्य तुल्यत्वात् प्रथमाध्यायादौ अपि अष्टमाद्यभिधान प्रसंगात् अष्टम नवम दशम इत्यादि प्रयोग प्रसंगस्य। यदा तु व्युत्क्रमेण गणना क्रियते तदा द्वितीयो अध्यायः पश्चात् गण्यमानः अष्टमादि विदेशत्वेन इष्यते। अतएव अत्र भाष्यकारः अग्रे कथयिष्यति भवत्येव, अर्थात् पूर्णग्रहणे तु क्रियमाणे चरमोपजातस्य गणनापेक्षयां पूर्णत्वात् सन्निवेशमात्रापेक्षया द्वितीये अष्टम व्यपदेशाभावः। द्वितीय विषये अष्टम इति व्यपदेशा नाम व्यवहारः न भवति इत्यर्थः। द्वितीय न्यासान्तरं चरमोपजातः गणनायां क्रियागणनायां पूर्वस्मिन् संख्येय अनपगते यदा संख्येयस्य ज्ञानं न भवति तदा तस्मिन् समये। तो एवं एतद् विषये अत्र कैयटः कथयति गणनां क्रियमाणायां पूर्वस्मिन् संख्ये अनपगते बुद्ध्या परिगृहीतत्वात् अपेक्षिते यत् बुद्धौ। तो एवं रूपेण अत्रोच्यते बुद्ध्या परिगृहीतत्वात् अपेक्षिते यद् बुद्धौ पश्चात् उजायते तत् प्रत्ययः। अर्थात बुद्धौ यस्य प्रस्फुटनं सम्यक् भवति स एव तत्र तेन रूपेण। तो एवं भूतः अत्र विचारः एतस्य भाष्यग्रन्थस्य अत्र विहितः वर्तते। अग्रे तावदुच्यते ये विचाराः साम्प्रतम् एतद्विषये समागताः तदपेक्षया यथा सूत्रस्य स्वरूपं वर्तते तथैव तस्य स्वरूपं स्वीकृतं स्यात् इति कश्चन वदति। तदा उच्यते यथा न्यासमेव वस्तनुचोक्तं तस्य पूर्णे इति अतिप्रसंगः उच्यते परिहृतमेतत्। अर्थात् एतस् विषये यथा तत्र सूत्रे स्वरूपं वर्तते तथैव स्वीकरणीयं। ननु चोक्तं तस्य पूर्णे इति अतिप्रसंगः उच्यते परिहृतम् एतत्। सः प्रसंगः परिहृतः कथं सिद्धं तु संख्यापूर्णे इति वचनात्। संख्यापूर्णे इति वचनात् तत्र सिद्धं वर्तते। अग्रे तावत् तो अत्र उच्यते परिहृतं लिंगम तो संख्यापूर्णे एव। लिंगम संख्यापूर्ण विषये भवति। अर्थात् पूर्ण प्रत्ययान्तः यन् लिंगम कथयति तल्लिंगम तस्य भवति इत्यर्थः। तदा उच्यते अत्र संख्याग्रहणं करणीयं वा न वा करणीयं। तत्तर्हि संख्याग्रहणं कर्तव्यं। भाष्यकारः कथमादधाति न कर्तव्यम्।
प्रकृतम अनुवर्तते तत्र संख्या ग्रहण क्व प्रकृतम संख्याया गुणस्य निमाने मैट इति सूत्रात् एवं तर्हि नेयम वृत्ति उपलभ्यते एवं अग्रे तावत् कथयति यत् तत्तर्हि कर्तव्यम् तो एवं अग्रे तावदुच्यते तत्तर्हि संख्या ग्रहणं कर्तव्यं न कर्तव्यं प्रकृतम् अनुवर्तते क्व प्रकृतं संख्या गुणस्य निमाने मैट् इति एवं तर्हि नेयं वृत्ति उपालभ्यते किं तर्हि वृत्तिस्थानम् उपालभ्यते वृत्तिस्थानं तत्र दीयते इत्यर्थः वृत्तिरेवात्र न प्राप्नोति किं कारणं प्रत्ययार्थाभावात् वृत्तिः न प्राप्नोति तदा उच्यते नैष दोषः वचनात् स्वार्थिको भविष्यति तो एवं अग्रे तावत् उच्यते एवं तर्हि नेयं वृत्तिः उपालभ्यते किं तर्हि वृत्तिस्थानम् उपालभ्यते वृत्तिरेव अत्र न प्राप्नोति किं कारणं प्रत्यार्थाभावात् प्रत्यार्थ तत्र वृत्तिर्नास्ति किं कारणं प्रत्यार्थाभावात् नैष दोषः वचनात् एवं अग्रे तावत् उच्यते अग्रे तावत् तत्र विषये उच्यते यत् वृत्तिस्थान उपालभ्यते वृत्तिरेवात्र न प्राप्त के कारण प्रत्यार्थाभाव नैष दोषः वचनात् स्वार्थिकः प्रत्यत्र भविष्यति अथवा पूर्वस्याः संख्यायाः परापरोक्षोत्पत्तिः वक्तव्या उत्तरा च संख्या आदेशः वक्तव्यः न्यूनः कृष्ण शब्दः तस्य अर्थः कः इति विषयेपि तत्र चिन्तनम् आवश्यकं वर्तते तस्मिन् विषये उच्यते अत्र वृत्तिस्थानम् उपालभ्यते वृत्तिस्थानस्य प्राप्तिः करणीया भवति तदा उच्यते कथं करणीयः तदा उच्यते एतस्मिन् विषये नैष दोषः वचनात् स्वार्थिकः भविष्यति अथवा पूर्वस्याः संख्यायाः परापेक्षया उत्पत्तिः वक्तव्या उत्तरा च संख्या आदेशः वक्तव्यः उत्तरा संख्या तस्य आदेशः भवति अथवा न्यूने अयं कृत्स्न शब्दः वर्तते न तु आधिक्ये चतुर्षु पंच शब्दः एवं अथवा सर्व एव द्व्यादयो अन्योन्यम अपेक्षन्ते अयम एका इति इमौ द्वौ एवं उत विचारः कश्चन प्रवर्तते अग्रे तावत् उच्यते नैष दोषः वचनात् स्वार्थिकः भविष्यति दृढेन अत्र उच्यते अथवा पूर्वस्याः संख्यायाः परोक्षया उत्पत्तिः वक्तव्या उत्तरा च संख्या आदेशः वक्तव्या अथवा न्यूने अयं कृष्ण शब्दो द्रष्टव्यः चतुर्षु पंच गब शब्दः इत्थमपि विचारः करणीयः भवति अग्रे तावत् उच्यते अथवा न्यूनोऽयं कृष्ण शब्दः द्रष्टव्यः चतुर्षु पंच शब्दः अथवा सर्व एव द्व्यादयः अन्योन्यम अपेक्षन्ते यद्येवं द्वितीयाध्याय अष्टम इति प्राप्नोति उच्यते तदा उच्यते न प्रकृत्यर्थात् बहिः सर्वा वृत्तिः प्रायेण लभ्यते पूर्णे स्यात् कथं वृत्तिर्वचनादि लक्ष्यतां तस्याः पूर्वं तु या संख्या तस्यां भवतु तद्धितः आदेशश्चोत्तरो पक्षः संख्या गुणस्य एवं एतस्य सूत्रस्य ज्ञानं क्रियते एतस्य सूत्रस्य विषये
संख्यावान। तो एवं अत्र उच्यते बहूनां वाचिका संख्या पूर्णश्चैक इष्यते। बहुवाचनां संख्या पूर्णा तत्र एकवचनत्वेन इष्यते। एकः इष्यते, एकः नाम एकवचनत्वेन द्विवचनत्वेन बहुवचने एकः इष्यते। अन्यत्वात् उभयो न्याया, अन्यत्वात् उभयो न्याया वाक्षीं शाखा निदर्शनम्। वाक्षीं शाखा निदर्शनम् इत्यस्य किं तात्पर्यं वर्तते? अत्र एतद्विषये उच्यते यत् वाक्षीं शाखा इति वाक्षीं शाखा निदर्शनम् एतद्विषये एतस्य अर्थम् उच्यते बहूनां पूर्वस्मात् पक्षात् अयं भेदः पूर्वत्र पक्षे सर्वम् एव अतिरोह भेदः पंच शब्दार्थः। पूर्वत्र समुदाय शब्दार्थः अव्यवस्थो नोपात्तः तेन वर्णः पदम् सर्वमपि तादृशं वर्तते। अग्रे तावत् एतद्विषये वाक्षीं शाखा इत्यत्र प्रतिस्मृति मूलाद्यभेद भेदः समुदायः प्रकृत्यर्थः एतस्य वर्तते। अवयस्तु तु शाखा प्रत्ययार्थः। एवं एतस्य विचारः अत्र संजातः। इत्थम् अग्रे तत्र सूत्रं वर्तते नान्तादसंख्यादेर्मठ। नान्तादसंख्यादेर्मठ इति सूत्रविषये अत्र कथयति काशिकाकारः डट इति वर्तते। नकारान्तात् संख्यावाचिनः प्रातिपदिकात् असंख्यादेः परस्य डटः मडागमः भवति। तदग्रे उच्यते नान्तात् संख्यादिर्मठ इति सूत्रे काशिकाकारः डट इति वर्तते नकारान्तात् संख्यावाचिनः प्रातिपदिकात् असंख्यादेः परस्य डटः मडागमः भवति। नान्तादिति पंचमी डटः आगम संबंधे षष्ठीं प्रकल्पयति। तो यत्र पंचम्याः विहितं यत् किमपि कार्यविशेषम् अत्र एतद्विषये उच्यते प्रातिपदिकादसंख्यादेः परस्य डटः मडागमः भवति इत्यस्य तात्पर्यं वर्तते। नान्तादिति पंचमी निर्देशादेव किमस्ति तत् उच्यते नान्तात् इति पंचमी डटः आगम संबंधे षष्ठीं प्रकल्पयिष्यति। तेन पंचानां पूर्णः पंचमः सप्तानां पूर्णः सप्तमः अष्टमः एकं भूता तत्र प्रयोगः वर्तते। नान्ताद् संख्यादेः मठ इति सूत्रस्य तो एवं एतेषां विचारः अत्र भगवता भाष्यकारेण विहितः। पंचानां पूर्णः पंचमः सप्तमः नान्तात् किं विषयते एतद्विषये अत्र उच्यते। रमे अत्र उच्यते नान्तादिति किं विंशतेः पूर्णः विंशः अत्र डट् प्रत्ययः तु भवति किन्तु मडागमः न भवति। असंख्यादैः इति किम् एकादशानां पूर्णः एकादशः
अर्थात असंख्यादि संख्यावाचक शब्द हो तदैव तत्र मडागमः भवति डटि सति अन्यथा न भवति। अग्रे तावत् भाष्य ग्रंथे तद् विषये विचारयामः। भाष्यकारः कथयति मडादिषु यस्य आदि तन्निर्देशः, मडादिषु यस्य आदि क्रियते तन्निर्देशः कर्तव्यः। कस्य आदि? अस्यादिर्भवति इति वक्तव्यम्। अग्रे तावत् तत्रैव उचितं लिखितं वर्तते यत् अत्र एतस्मिन् विषये उच्यते मडादिषु यस्यादिः क्रियते तन्निर्देशः कर्तव्यः, यस्यादिर्भवति तत्स वक्तव्यः। अधिक्रियमाणे अत्र मडादिषु यस्यादिः क्रियते तन्निर्देशः कर्तव्यः, अस्यादिर्भवति इति वक्तव्यम्। अक्रियमाणे प्रत्याधिकारात् प्रत्ययः अविवेकः स्यात्। एतस्मिन् विषये तत्र प्रश्नः भवति अक्रियमाणे प्रत्याधिकारात् प्रत्ययः अयं विज्ञायते। अक्रियमाणे प्रत्याधिकारात् प्रत्ययः अयं विज्ञायते, तत्र को दोषः? तत्र प्रत्याधिकारात् अत्र प्रत्ययग्रहणम् अत्र विषये अग्रे कथयति वार्तिककारः प्रत्ययान्तरे हि सति स्वरे दोषः, प्रत्ययान्तरे हि सति स्वरे दोषः भवति। 20तमः एष स्वरः प्रसज्येत विषम तितमम इत्यादि प्रयोग एते सर्वे दत्ताः सन्ति। प्रश्नः भवति स तर्हि तथा निर्देशः कर्तव्यः। भाष्यकारः कथयति न कर्तव्यः। प्रकृतं डट् ग्रहणम् अनुवर्तते, क्व प्रकृतं तस्य पूर्णे डट् इति सूत्रमात् तद्वै प्रथमानिर्दिष्टं षष्ठी निर्देशेन च इह अर्थः नान्तादि तेषा संख्या तत्र नवीनी किं प्राचीना वर्तते। तो एतद् विषये पश्यामस्तावत् वयं यत् अत्र एतद् विषये उच्यते प्रत्यांतरे हि सति स्वरो दोषः चेत् अन्यः प्रत्ययः कश्चन क्रियते तदा उच्यते प्रत्यांतरे हि सति स्वरे दोषः, प्रत्यांतरे सति स्वरो दोषः स्यात्। 20तमः 20तमः अत्र तम प्रत्ययः वर्तते, तर्हि पित्वात् अनुदात्तः भवति। अत्र एष स्वरः प्रसज्येत 20 इत्यादि। एवं अग्रे तावत् प्रश्नः भवति एष स्वरः प्रसज्येत 20तमं नवम्। अग्रे तावत् उच्यते सतरि तथा निर्देशः कर्तव्यः न कर्तव्यः। प्रकृतं डट् ग्रहणम् अनुवर्तते, क्व प्रकृतं तस्पूर्णे डट् इत्यत्र तो तद्वै प्रभादृष्टं षष्ठी निर्देशेन समाचारतम्। तो एवं एतद् विषयेऽपि निर्देशः कृतः वर्तते। अत्र विषये अग्रे तत्र भाष्यकारः प्रतिपादयति तस्य पूर्णे डति तद्वै प्रथमादिष्टं षष्ठी निर्दिष्टेन च इह अर्थः नान्ताद् इत्येषा पंचमी डति ति प्रथमायाः षष्ठीं तो एवं अग्रे अत्रैव भाष्यकारः विचारन् कथयति प्रत्यय विधिरयम्
न च प्रत्ययविधौ पंचम्याः प्रकल्प्यः भवति नायं प्रत्ययविधिः विहितः प्रत्ययः प्रकृतश्चानुवर्तेते एवं इत्थम अत्र विचारः सञ्जातः। अग्रे तावत् सूत्रं वर्तते षट् कतिपय चतुरां थुक् इति वर्तते। अर्थात् अत्र षट् कतिपय चतुरां थुक् इत्यत्र डट् इत्यस्यापि अनुवृत्तिर्भवति। तदिह सप्तम्या विपरिणम्यते षट् कतिपदानि। तो एवं एतद् विषये प्रतिपादयन् अत्र काशिकाकारः वदति एतस्य षट् कतिपय चतुरां थुक् इति सूत्र विषये डट् अनुवर्तति है। सप्तम्या विपरिणम्यते, सप्तम्यं तस्य विपरिणामः भवति। तेन षट् कतिपय चतुर्। अत्र विषये भाष्यकारः एतस्य सूत्रस्य आशयं स्वरूपं च प्रतिपादयति। क्षम्यताम्, अत्र काशिकाकारः यद् वदति अत्र डट् इत्यनुवर्तते तदि सप्तम्या विपरिणम्यते षट् कतिपय षट् अग्रे एतस्य विषये उच्यते यत् षट् कतिपय चतुर इत्येतेषां शब्दानां षट्कति अग्रे तावत् एतत् विषये उच्यते कतिपय शब्दः न संख्या। कति शब्दस्तु संख्यावाची वर्तते किन्तु कतिपय शब्द संख्यावाची नास्ति। तस्मात् अत्र विषये काशिकाकारः कहते कतिपय शब्दः न संख्यावाचकः तस्मात् तस्य अस्मादेव ज्ञापकात्। अगर प्रतिस्वरूप ज्ञापकात् तस्य स्वरूपं भवति। अत्र विषये तस्य अस्मादेव ज्ञापकात् डट् प्रत्ययः विज्ञाते। अर्थात् यदा संख्यावाची नास्ति तर्हि डट् प्रत्ययः कथं स्यात्। यदा डट् प्रत्ययः नहीं तर्हि मडागमः कथं स्यात्। अत्र भाष्यकारः अत्र काशिकाकारः प्रतिपादयति तस्य अस्मादेव ज्ञापकात् तस्य डट् प्रत्ययः अनेनैव ज्ञाप्यते। यदि डट् सत्येव चतुर्थ शब्दस्य अत्र डट् प्रत्ययस्य स्वरूपम् अस्ति। अग्रे तावत् एतद्विषये अयं कथयति षण्णां पूर्णः षष्ठः कथितः कतिपयतः चतुर्थः चतुरश्छायाया एवं षण्णां पूर्णः षष्ठः कतीनां पूर्णम् इति कथितः कतिपयतः अग्रे तावत् उच्यते बहुगण बहुडर संख्या। अत्र पूर्ण विषये अत्र एवं चतुर्थ शब्द संख्या वाची अस्ति एव। तो चतुरश्छायतावाद्यक्षर लोपश्च चतुर्णां पूर्णः तुर्यः एवं रूपेण एतस्य प्रयोगः अत्र समागतः। एतस्य विषये अत्र भाष्यकारः किं वक्ति तावत् विचारयामः। भाष्यकारः कथयति
चतुरः छ यतौ आद्यक्षर लोपश्च इति वक्तव्यम्। चतुर शब्दस्य छ प्रत्यय यत प्रत्यय भवतः आद्यक्षर लोपश्च भवतः यम एवं यमेव। अग्रे तावत् उच्यते चतुरश्यतौ वक्तव्यौ आद्यक्षर लोपश्च वक्तव्यः तीयस्य तुर्यम्। अग्रे तावत् अत्र भाष्यकारः तद्विषये प्रतिपादयति यत् अथ किमर्थं ठट् थुकौ पृथक् क्रियते। ठट् इत्यस्य थुक् इत्यस्य पृथक्करणं कथम् उच्यते न सर्वं ठट् एव वा इत्यस्य तो एवं अग्रे तत्र उच्यते किमर्थम् अत्र षट् थुकौ पृथक् क्रियते न सर्वं ठडेव वा स्यात् थुगेव। अतः अत्र विवाह किमर्थः कृतः। भाष्यकारः कथयति ठट् थुकोः पृथक्करणं पदान्त विधि प्रतिषेधार्थं। पदान्त विधि प्रतिषेधार्थम् एतत् पृथक्करणं वर्तते। ठट् थुकोः पृथक्ग्रहणं क्रियते पदान्त विधि प्रतिषेधार्थं। पदान्त विध्यर्थम इति वैष्णवैः। एवं अग्रे तावत् उच्यते ठट् थुकोः परीक्षायां अत्र उच्यते ठट् थुकोः पृथक् ग्रहणं क्रियते किमर्थं पदान्त विधि प्रतिषेधार्थं। पदान्त विध्यर्थम पदान्त प्रतिषेधार्थं च अत्र विधानं करणीयम्। पदान्त विध्यर्थं तावत् कौशल्यादि गण विशेष। एवमेव पदान्त विध्यर्थं तावत् पर्णमयानि पंचयानि भवन्ति। एवं एतद् विषये विचारः आयातः। पदान्त निवृत्त्यर्थं तावत् पर्णमयानि पंचथानि भवन्ति रथा सप्तथः। पदान्तस्य इति न लोपो यथा स्यात्। पदान्त प्रतिषेधार्थं तत्र षष्ठः इति शब्दः पदान्तस्य इति जस्त्वं मा भूत्। तो यह चतुर्थ इति पदान्तस्य इति निविसर्जनीयः मा भूत्। एवं रूपेण एतस्यापि सूत्रस्य व्याख्यानं सम्यक्तया कैयटेन नागेशभट्टेन च विहितम्। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।